मीनाक्षीपञ्चरत्नम् उद्यद्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पुष्पप्रभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेविता मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्री श्रीचक्राङ्कितबिन्दुमध्यवसतीं श्रीमत्सभानायकीं श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारा निधिम् श्रीमत्सुन्दरनायकीं भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणा वेणुमृदं गवाद्यरसिकां नानाविधाडम्बरां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारा निधिम् नाना योगिमुनीन्द्रहृन्निवसतीं नानार्धसिद्धिप्रदां नानापुण्यविराजिताङ्घ्रियुगलां नारायणे नार्चितां नादब्रह्ममयीं परात्परतरां नानार्धतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारा निधिम् इति श्रीमदादिशङ्कराचार्यविरचितमीनाक्षी मीनाक्षीपञ्चरत्नम्